ॐ नमश्चण्डिकायै। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्रा सर्वभूतोपकारकं दिव्यास्तु कवचं पुण्यं तशृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकम्। पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमम्। नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिता उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयाताः शरणं गता। न तेषां जायते किञ्चित् दशमं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। यैस्तु भक्ता स्मृतानुनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान्न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना। माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया। श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता। इते त्या मातरा सर्वः सर्वयोगसमन्वितः नानाभरणशोभाढ्या नानारत्नोपशोभिता। दुष्यन्ते रथमारूढा दिव्या क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं फलं च मुसलायुधम्। खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्गमायुधमुत्तमम्। दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधानित्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिने। त्राहि मां देवि दुष्पेष्ये शत्रूणां भयवर्धिनि प्राचां रक्षतु मामैन्द्री अग्नेयामग्निदेवता। दक्षिणेव तु वाराही नैऋत्यां खड्गधारिणी प्रतिचां वारुणी रक्षे वायव्यां मृगवाहिनी। उदिचां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वब्रह्माणि मे रक्षे धस्ताद वैष्णवी तथा। एवं दश दिशो रक्षे चामुण्डा शववाहना जाया मे चाग्रतः पातु विजया पातु पृष्ठतः। अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षे दुमामुद्नी व्यवस्थिता। मालाधारी ललाटे च भ्रुवो रक्षेद् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके। शाङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोद्वारवासिनी। कपलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकाया सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे चामृतकला जिह्वाया च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका। घण्टिका चित्रघण्टा च महामाया च तालुके। कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला। ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिः कण्ठे नलिका नलकूबरी। स्कन्धयो खड्गिनी रक्षेत् बाहू मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च। नकाशूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी। स्तनौ रक्षे महादेवी मनः शोकविनाशिनी। हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा। पुतना कामिका मेढ्रं गुहे महिषवाहिनी। कट्यां भगवतीं रक्षे जानुनी विन्ध्यवासिनी। जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी। गुल्फयोर्नारसिंही च पादापृष्ठे तु तेजसी। पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी। नखान्दंष्ट्राकराली च केशांश चैवोर्ध्वकेशिनी। रोमकूपेषु कौबेरी त्वचं वागेश्वरी तथा। रक्तमज्जावसामांसा न्यस्थि मेदासि पार्वती। अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा। ज्वालामुखी नखज्वालामभेद्या सर्वसन्धिषु। शुक्रं ब्रह्माणि मे रक्षे छायां शक्रेश्वरी तथा। अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी। प्राणापानौ तथा व्यानमुदानं च समानकम्। वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना। रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी। सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा। आयु रक्षतु वाराही धर्म रक्षतु वैष्णवी। यशिः कीर्ति च लक्ष्मीं च धनं विद्यां च चक्रिणी। गोत्रमिन्द्राणि मे रक्षेत् पशुं मे रक्ष चण्डिके। पुत्रान् रक्षेन्महालक्ष्मीर्भार्या रक्षतु भैरवी। पन्थानं सुपथा रक्षेन्मार्गक्षेमकरी तथा। राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता। रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु। तत्सर्वरक्ष मे देवी जयन्ती पापनाशिनी। पदमेकं न गच्छेतु यदिच्छेच्छुभमात्मनः। कवचेनावृतो नित्यं यात्र यत्रैव गच्छति। तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः। यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम्। परमेश्वर्यमतुलं प्राप्तसे भूतले पुमान्। निर्भयो जायते मर्त्यः शाङ्ग्रमेष्वपराजितः। त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्। इदं तु देव्याः कवचं देवानामपि दुर्लभम्। यः पठे प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः। दैविकला भवेतस्य त्रैलोक्येष्वपराजितः। जीवेद्वर्षशतं साग्रामपमृत्युविवर्जितः। नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः। स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जलजाश्चोपदेशिकाः। सहजाकुलजामाला डाकिनी शाकिनी तथा अन्तरिक्षचराघोरा डाकिन्यश्च महाबला। ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेतालः कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनाथस्य कवचे हृदि संस्थिते मनोन्नतिर्भवेद्राज्यं तेजोवृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशती चण्डी कृत्वा तु कवचं पुरा। यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिनयां सन्ततिः पुत्रपौत्रिकी। देहान्ते परमं स्थानं यत्स्युरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः। लभते परमं रूपं शिवेन सह मोदते।